into Hasta. While I was in Bombay, away from my guru, I had to compromise on mudras whenever I was composing my new padams. This made me go deep into Hastalakshana Deepika, the text for Mohiniyattam mudras, and it took 1.5 years for me to source and research on this text by an anonymous author. This CD, Hasta, consists of 24 mudras from Hastalakshana Deepika with its origin, lakshanas, classifications and vinyogas. Mishra mudras are also demonstrated in this CD. Mishra mudras are derived from the combinations of basic 24 mudras. I am sharing my rich experience in this venture with like-minded souls and to my juniors in this field. With all humility, I dedicate Hasta to Mohiniyattam. हस्तपदागो मुद्राख्य कटगो मुष्टिरित्यपि कर्तरी मुखसंज्ञश्च शुगदुण्डकपित्थक हंसपक्षश्च शिखरो हंसास्य पुनरञ्जलि अर्धचन्द्रश्च मुकुरो भ्रमर सूजिकामुखः पल्लव त्रिपदागश्च मृगशीर्षाह्वयस्तथा पुनः सर्पशिरसज्ञो वर्धमानक इत्यापि अराळ ऊर्णनाभश्च मुकुल कटकामुखः चतुर्विंशतिरित्येते करा शास्त्रज्ञसम्मता. Pataka. This gesture was employed by Indra when he held Vajrayuta in his hand to suggest battle readiness. Classifications are Rishi, Guha, Devata, Shiva, Varna, Rakta and Kula, Kshatriya. नमिदा अनामिगायस्य पदागः सगरस्मृतः सूर्यो राज गज सिंहो वृषभो ग्राह तोरणं लता पताक वीजिश्चरथ्य पाताल भूमयः जघनं भाजनं हर्म्यं सायं माध्यं दिनं घनं वल्मीकं ऊरुर्दासश्च चरणं चक्रं
वसनम् अशनिर्गोपुरम् शैत्यं शकटं सौम्य कुब्जको कवाटम् उपधानश्च परिघाङ्घ्रि लतार्गळे षट्त्रिंशत् भरतेनोक्ताः पताक असंयुतकराः दिवसं गमनं जिह्वा ललाटं गात्रमेव च इव शब्दश्च दूत सैकत पल्लवः असंयुक्तपताकाख्य दशहस्त समीरिता Mudrakhyam. This mudra was held by Shiva as Dakshinamurti, who taught Tattvajnana to rishis. Classification of Mudrakhyam. Rishi Shuka, Devata Chaturanana Brahma, Varna Sveta Kula Sangirnam. अंगुष्टस्य दुदर्जन्या यग्रदो मिलिदो भवेत् शेषं विस्लथितं यस्य मुद्राख्य सगरस्मृतः वर्धनं चलनं स्वर्गं समुद्र सान्द्र विस्मृतिः सर्व विज्ञापनं वस्तु मृत्युश्च ध्यानमेव च उपवीतं ऋजु प्रोक्ता मुद्राख्यस्तु त्रयोदश हस्तास्तु संयुत प्रोक्ता नाट्यसिद्धान्तवेदिभिः चित्तं चिन्ता अभिलाषश्च स्वयं चैव तथा स्मृतिः पुनः ज्ञानञ्च सृष्टिश्च पश्चात् प्राणपराभवौ भाव्यर्थश्च नञर्थश्च चतुर्थी द्वादशोऽभियाः असंयुक्ता मुनीन्द्रैस्तु करामुद्राह्वया स्मृताः Katakam. This mudra was used by Saraswati when she bestowed prayer beads to her devotees. Rishi
विश्ववसु देवता वाल्मीकि वर्ण श्वेता कुल विद्याधर अंगुष्टांगुलिमूलं तु संस्पृश्येद्यदि मध्यमा मुद्राभिधानहस्तस्तु खड्गाख्यं व्रजेत्तदा विष्णु कृष्णो हली बाणः स्वर्णं रूप्यं निशाचरी निद्रा प्रधानयोषित श्री वीणा तारा स्रगुल्पलं रक्षः किरीट परिघं विशेष स्यन्तनं पुनः सहार्थो विंशति कराः संयुक्तकटकाह्वयाः कुसुमं दर्पणं नारी होम स्वेदोल्प वाचकं शब्दः तूनीर सुरभिः निर्दिष्टाः कटकाभिधाः असंयुक्ता नवकराः नाट्यशास्त्रविशारदैः Mushti. This gesture was used by Vishnu when he fought the Asuras Madhu and Kaitava. Rishi Indra, Devata Chandra, Varna Neela and Kula Shudra. अंगुष्ठतर्जनी पार्श्व आश्रितोऽङ्गुलयः परा आगुञ्जिताश्च यस्य स्युः सहस्तो मुष्टिसंज्ञकः सूत उपवर्ग लावण्यं पुण्यं भूतञ्च बन्धनं योग्यं स्थितिश्च गुल्भश्च आकर्षणं चामरं यमः पंकं औषधी शापौच डोळ दानं
प्रदक्षिणं घननं त्याग कुन्दौ च विक्रमं तपनं तथा उत्कीर्णं प्रसवं चैव हस्तास्ते पञ्चविंशति मुष्टिसंज्ञा मुनीन्द्रैस्तु संयुक्ता परिकीर्तिता वृथार्थश्च भृशार्थश्च धिगर्थ सचिवस्तथा लङ्घनं सहनं दानम् अनुवादं जयं धनुः अस्मत्शब्दैकवाक्यं तु जरा हरण भोजने अयुक्तमुष्टि नामानः करा पञ्चदशोदिताः Kartari Mukha. This gesture was used by Parvati to smear bhasma on her forehead as part of the austerity to attain Shiva as her husband. Rishi, Markandeya, Devata, Maheshwara, Varna, Sweta and Kula Rishi. कनीयः सुन्नदायत्र त्रिस्रः स्विन्नदाः पराः अङ्गुष्ठस्तर्जनीपार्श्वं संस्पृशेद्भरदर्षभः कर्तरीमुखमित्याहु हस्तं तं नृत्तवेदिनः पापः श्रमो ब्राह्मणश्च कीर्ति कुम्भे गृहं व्रतं शुद्धिः तीरञ्च वंशश्च शुदा श्रवण भाषणे गर्भ अवसान मृगया नाट्यज्ञैर्मुनिपुङ्गवैः कर्तरीमुख हस्तास्तु संयुक्ता षोडश स्मृताः युष्मत् अर्थैक वचनं समयः क्रमः बहूक्तिरस्मृधर्थश्च मर्त्यो वक्त्रं विरोधिता बालको
वर्णकुलश्चापि नृत्तज्ञैः समूदीरिताः कर्तरीमुख हस्ताख्यो असंयुक्ता दशैव हि Shukatunta. This act of Vishnu seizing the serpent Vasuki and coiling him around the Mandara mountain. Rishi, Narada, Devada, Padma, Garbha, Vishnu, Varna, Sweta and Kula Rishi. भ्रूलदेव यदा वक्रा तर्जन्यं गुष्टसंयुता नमिदा अनामिगा शेषै कुञ्जिदो दञ्जिदे तदा शुघतुण्डकमित्याहु राजार्या भरतर्षभ हस्तोऽयम् अंकुशे चैव पक्षिं येव प्रयुज्यते Kapitha. This gesture was used by Hanuman when he selected Samipya rather than Sayuja with Rama. Rishi Ananda, Devata Vishnu, Varna Pita and Kula Brahmana. नमिदा अनामिगा पृष्ठ अंगुष्टो यदि संस्पृशेत् कनिष्ठिगासु नम्राज यस्मिंस्तु सगरस्मृतः कविध्याख्यश्च विद्वल्भि नृत्तशास्त्रविशारदैः वागुर संशय पिञ्च पानं स्पर्शो निवर्तनम् बहिः पृष्ठावतरणे पदविन्यासमित्यपि संयुक्तास्तु कवित्थाख्य दशहस्ता समीरिता Paksha. This gesture was used by Krishna when he licked the stolen curds. Rishi, Vasanta, Devata, Surya, Varna, Dhumra and Kula Gandharva. अंगुल्यश्च यथा पूर्वं संस्थिता यदि तस्यदु सहस्तो हंसपक्षाख्यो भण्यते भरतादिभिः चन्द्रो वायुर्मन्मथश्च देवो
पर्वत सानवः नित्य बान्धव शय्याश्च शीला सौख्यं उरः स्तनं वसनं वाहनं व्याज शयनं पतनं जनः ताडनं छादनं चैव व्यापनं स्थापनं तथा आयानं नमनं चाध मज्जनं चन्दनं तथा आलिङ्गनं चानुयानं पालनं प्रापणं गदा कपोलम् अंसः केशञ्च विधेय अनुग्रहौ मुनिः इति शब्दाभिधेयश्च मत्स्यं पूजन कच्छपाः हंसपक्षाख्य हस्तास्तु चत्वारिंश द्वयोत्तराः संयुक्ता नाट्यशास्त्रज्ञैः कलाता मुनिपुङ्गवैः युष्मद्बहूक्ति घट्कौ रुद्निदानी अहम् अग्रतः परशूर् हेतिर् आह्वनम् उत्सङ्गप्राप्ति वारणे अयुक्तहंसपक्षाख्य हस्ता एकादश स्मृताः Shikhara. With this gesture, Shiva inscribed circle on the earth to define the battle boundaries for Jalandhara. Rishi Parjanya, Devata Chakrapani, Varna, Tamra and Kula Kshatriya. पुरदो मध्यमां चापि पृष्ठतस्तर्जनीं नयेत् कबित्थ हस्तस्तु तदा प्राप्नुयात् शिखराभिधा संचारं
चरणौ नेत्रे दर्शनम् मार्गणे कर्णौ पानं कराश्चाष्टौ संयुक्तशिखर स्मृताः Hamsasya. This mudra was used by Shiva when he taught his son Guha the archery. Rishi, Parshuram, Devata, Raghuram, Varna, Tamara and Kula Deva. सन्नदाश्चलदग्रास्य स्तर्जन्यङ्गुष्ठमध्यमा इदरे चोन्नदे यत्र हंसास्यं तदुदीरितम् कनीनिका मृदु धूलिः पाण्डरो नील लोहितो करुणा रोमराजिश्च संस्मृत मुनिपुङ्गवैः हंसास्य हस्ता नृत्तज्ञैरष्टावेव हि संयुताः वर्षारम्भः केश रोमरेखा त्रिवलि रित्यपि असंयुक्तास्तु चत्वारो हंसास्याख्य करस्मृता Anjali. Agastya used this gesture while he drank the 7 seas in order to save the inhabitants of the earth. Rishi, Vishnu, Devata, Varuna, Varna, Sweta and Kula Kshatriya. करशाखाश्च विश्लिष्टा मध्यं हस्तदलस्यदु किञ्चिदा कुञ्चिदा यस्य गदिदः सोञ्जलीकरः प्रवर्षं वमनं वह्नि प्रवाहः प्रस्वनः प्रभाः मूर्धजः कुण्डलं चैव सन्ताप
सम्भ्रम सदा नदी स्नानं प्रवाहश्च रुचिरं नाट्यकोविदैः संयुक्ताञ्जलि नामानो हस्ताः पञ्चदशोदिताः अयुक्ताञ्जलि नामान उभावेकः करस्मृतौ शाख क्रोधश्च विद्वल्भिर्नाट्यशास्त्रविशारदैः Arthachandra. This mudra was used by Shiva when he seized the moon to place it on his head as ornament. Rishi Atri, Devata Mahadeva, Varna Dhumra and Kula Vaishya. Angushtam tarjaninjavi varjayitveratara kramal ईषदा कुञ्जितं यत्र सोर्धचन्द्रकरस्मृत यद्यर्थश्च किमर्थश्च वैवश्यर्थ नभःस्थलम् धन्यो दैवं स्मृतिश्चापि तृणं पुरुषकुन्तलं संयुक्तास्त्वर्ध चन्द्राख्य हस्ता नवसमीरिताः प्रस्थानं मन्दहासश्च किं शब्दश्चापि कुत्सनम् असंयुक्तार्थ चन्द्राख्यायत्वर सकरस्मृतः Mukura. When Kashyapa, the son of Brahma, made special earrings for his wife Aditi, this gesture was used. Rishi Kapila, Devata Garuda, Varna Dhumra and Kula Khejara. मध्यमानामिगानं रे अंगुष्ठोऽपि परस्परं यद्यारभते स्पर्शाय मुगुरः सकरो मद दंष्ट्रं वियोग जंघा च नितंबो वेद सोदरो स्तंभश्च उलूखलं वेगी
पिशाचः पुष्टिरित्यपि एकादश समादिष्ठा संयुक्तमुकुराः कराः विमतो भ्रमरो रश्मिः कोप सुष्टुः च कङ्कणं ग्रीवागदं निषेधोऽपित्ययुक्त मुकुरानव Bhramara. This gesture was employed by three Vedas when they assumed human form and appeared before Brahma. Rishi, Vajrayudha Indra, Devata, Brihaspati, Varna, Mukta and Kula Deva. नमिदातर्जनीयस्य सहस्तो भ्रमराह्वय गरुत् गानं जलं छत्रं दन्तिकर्णौ मनीषिभिः भ्रमराख्यास्तु संयुक्ताहस्तः पश्च समीहिताः गन्धर्वो जन्म भीतिश्च रोदनी नाट्यकोविदैः भ्रमराख्यस्त्व संयुक्ताश्चत्वार समुदीरिताः Suchika Muha. Brahma used this gesture to declare he was unique. Rishi, Surya, Devata, Vishwakarma, Varna, Sweta and Kula Deva. मध्यमानामिगा पृष्ठ मंगुष्टो यदि संस्पृशेल कनिष्ठिगा कुंजिदा च सूझिमुखकरस्तु स भिन्नम् उत्पतनम् लोको लक्ष्मणं पातम् अन्यतः मासो भ्रू शिथिलम्
मुखादश एकः कष्टं जडो अन्यश्च बहुक्ति श्रवणः कला पुरायमेते राजश्च किञ्चित् साक्षी निरासनम् आगच्छ गच्छं युद्धाय सूचीमुखकर स्मृताः षोडशैव हि नाट्यज्ञो रसयुक्ता मनीषिभिः Pallava. This gesture was used by Kashyapa when he shows the location of Amrita to his son Garuda. Rishi, Balakhilya, Devata, Vainadeya Garuda, Varna, Mishra and Kula Sangirna. मूलं चानामिकाङ्गुल्या अङ्गुष्टो यदि संस्पृशेत् यस्मिन् तु नृत्रशास्त्रज्ञै पल्लवः सगरस्पृदा वज्रं पर्वत शृङ्गं च गोकर्णौ नेत्रे दीर्घिमा महिषः परिघः प्रासो जन्तु शृङ्गं च वेष्ठनम् संयुक्तपल्लवाख्यस्तु हस्तानवसमीरिताः दूरं पणं च धूमश्च उच्छं वेत्रं च शालयः अयुक्त पल्लवाख्यस्तु हस्ताः षट्समुदीरिताः Tripatakam. This gesture was used by Brahma, the creator, when he saluted the supreme divinity. Rishi, Shiva, Devata, Parabrahma, Varna, Shweta and Kula Brahmana. अंगुष्टकुञ्जिदागार तर्जनीमूलमाश्रिता यदि स्यात्सगर प्रोक्तो त्रिपदागा मुनीश्वरै
हस्तं आदि अये पानं शरीरं याचनं बुधैः षडेते त्रिपताकाख्यसंयुक्ता संस्मृताः कराः Mrigashirsha. Shiva chose Nandi as his vehicle when he intended to meet his bride Parvati on his wedding day. Rishi, Nandi, Devata, Sadashiva, Varna, Shweta and Kula, Shridha. मध्यमानामिका मध्य मंगुष्टो यदि संस्पृशेत् मृगशीर्षकहस्तोऽयं कथितो मुनिपुङ्गवै सयुग्मयेव हस्तोऽयं मृगे च परमात्मनि Mahavishnu used this gesture to offer protection to Devas from the arrogant doing of King Mahabali. Rishi, Vasava, Deva, Shiva, Varna, Harita and Kula Deva. अंगुल्य संहदा सर्वा सहांगुष्ठेन यस्य च तथा निम्नतलैश्चैव सदु सर्पशिराकरा चन्दनं भुजगोमान्त्य मर्घ्यं विकिरणं मुनिः दन्तिकर्णा विधूनश्च रक्षा संवाहनं तथा नवहस्तास्तु संयुक्ता Vardhamanagam. When Shiva used mountain Meru to make it as his bow. Rishi, Jinna, Devata, Rati Vallabha, Varna, Dhumra, Kula, Gandharva. स्पृशेल प्रदेशिनी यत्र रेखामंगुष्टमध्यगां कुञ्जितोदञ्जिताश्लेष सहस्थो वर्धमानग स्त्री कुण्डलं रत्नमाला जानु योगी च दुन्दुभिः
अम्बष्टोऽपि च हस्ताषट्संयुता वर्धमानकः आवर्तो नाभि कूपा च त्रयो हस्तास्त्व संयुत Arala. When Parvati quarreled with Shiva, she used this gesture to accuse him. Rishi, Durvasa, Devata, Maricha, Varna, Rakna and Kula Brahmana. तर्जनी मध्यमां रेखा अंगुष्टो यदि संस्पृशेल कुंजिदो दंजिदाश्चान्य अराळः सगरस्मृदा मूढो वृक्षश्च कीलश्च कुक्मलश्च अंकुरः अराळकास्तु पञ्चैते कथिता नाट्यकोविदैः Mahavishnu as Narasimha used this gesture to tear apart the bowels of Daitya Hiranyakashipu. Rishi, Shartulaka, Devata, Kurma, Varna, Ratna and Kula Kshatriya. ऊर्णनाभपदागारा पञ्चाङ्गुल्यश्च यत्र हि ऊर्णनाभाभिध प्रोक्त सहस्तो मुनिपुङ्गवै तुरगश्च फलम् व्याघ्रो नवनीतं हिमं बहुः अम्भोजम् ऊर्णनाभाख्या हस्ताः सप्तैव संयुताः Mukula. Hanuman used this gesture when he tried to seize the sun, mistaking it for a bimba fruit. Rishi, Vishakila, Devata, Chandra, Varna, Kashaya, Kula, Sangirna. पञ्जानामङ्गुलीनां च यद्यग्रो मिलितो भवेल सुष्टु यत्र च विज्ञेयो मुकुलाख्यकरो बुधै
मृगालो वानरो म्लानि विस्मृतिर्मुकुलाह्वयः चत्वार एव हि कराः कथिता नाट्यवेदिभिः Kadagamukha. Kamadeva used this gesture when he aimed his special arrow at the meditating Shiva. Rishi, Bharata, Devata, Panjasyaka, Niram, Neela, Kulam, Apsara. मध्यमातर्जमी मध्य अंगुष्टप्रवशेद्यदि शेषासन्नमिदा यत्र सहस्त खड्गामुख कंचुक किंकरः शूरो मल्लो बाणविमोचनं बन्धनं च षडैते स्युः संयुक्त कटकमुखः ब्रह्म महाविष्णु शिव सरस्वती महालक्ष्मी पार्वती गणेश सुब्रह्मण्य अनंत शयन इंद्र भूमि देवी दक्ष जयंत काम अग्नि सूर्य वरुण वायु चंद्र बुद्ध
अय्यप्प रुक्मिणी दुर्गा भद्रकाली बलभद्र भूत यम लिंग कामधेनु श्रीवत्स कल्पवृक्ष वैकुंठ अमृत यादव वसुदेव देवकी कुबेर नारद मत्स्य कूर्म वराह नरसिंह वामन परशुराम श्रीराम बलराम श्रीकृष्ण कल्की धृतराष्ट्र पांडुराज विदुर धर्मपुत्र भीम अर्जुन नकुल सहदेव पांचाली दुर्योधन दुःशासन कर्ण दशरथ श्रीराम भरत लक्ष्मण शत्रुघ्न रावण सुग्रीव बलि जाम्बवान् सीता लवकुश हनुमान् अयोध्या राज्ञी लंका
अमृतं दुग्धं तैलं दधि रुचि अधरं दन्तं बाहुः बदिरः दीपं मयूरं अन्नपक्षी कोकिलः लिखति वसन्तकाल उद्यानम् अमङ्गलं स्वप्नम् आदेशः क्रयणम् आदरेण भाषणम् क्रिया युद्धं मास प्रातः शिरच्छेदः विघ्नं सत्यम् उत्सव आर्जवयुक्तः चारु चन्दनलेपनम् मधु वन यागं सुन्दरी I hope the effort I have taken for this offering, Hasta, will be useful to those who have dedicated themselves to Mohiniyattam. Thank you. Shri Gurubhyo Namah.